Hello, everybody. We shall wait for a little more time. Our friends also will join us. Let me pin the comment. Hello everybody, I am Fatemeh Moazzami Peyro. I am studying Ayurvedic medicine in Jaipur. We are going to continue our live session on Charaka Samhita chanting. In previous class, we completed Charaka Samhita Chikitsasthana chapter 17, shlok number 1 to 68. Today we shall continue our chanting from shlok number 68. Please let me invite Dr. Ashwini to join us. Hello, Dr. Ashwini. Hello, namaste. Namaste, welcome. Thank you so much. We shall continue. Okay, we will continue the chanting. Thank you so much. Is it visible? Shlokas? Yes. Can you see the shlokas? Yes, yeah, it's so good. Okay. Thank you. Shloka number 68. 68, second line. Yesham pranahara varjya. Esham pranahara varjya. Ghorasthehya shukarinaha. Ghorasthehya shukarina. Bheshajai sadhyayapyanstu. Bheshajai sadhyayapyanstu. Kshipram bhishagupacharet. Kshipram bhishagupacharet. Upekshita daheyurhi. Upekshita daheyurhi. Shushkam kakshamivanalaha. Shushkam kakshamivanalaha. Karanasthanamulaikyat. Karanasthanamulaikyat. Ekameva chikitsitam. Ekameva chikitsitam. Dvayorapi yatha drishtam. Dvayorapi yatha drishtam. Dvayorapi yatha drishtam. Dvayorapi yatha drishtam. Rishibhistat nibodata. Rishibhistat nibodata. Hikkashvasarditam snigdhaihi. Hikkashvasarditam snigdhaihi. Adau svedairupacharet. Adau svedairupacharet. Aktam lavanatailena. Aktam lavanatailena. Nadi prastara sankaraihi. Nadi prastara sankaraihi. Tairasya ghratitha shleshma. Tairasya ghratitha shleshma. Srothasvabhiviliyate. Srothasvabhiviliyate. Khani mardavamayanti. Khani mardavamayanti. Tato vatanulomata. Tato vatanulomata. Yatha drikunjeshvarkamshu. यथा त्रिकुञ्जेष्वर्कांशु तप्तं विष्यन्दते हिमम्। तप्तं विष्यन्दते हिमम्। श्लेष्मा तप्तस्थिरो देहे। श्लेष्मा तप्तस्थिरो देहे। स्वेदैर्विष्यन्दते तथा। स्वेदैर्विष्यन्दते तथा। स्विन्नं ज्ञात्वा ततस्तूर्णम्। स्विन्नं ज्ञात्वा ततस्तूर्णम्। भोजयेत् स्निग्धमोदनम्। भोजयेत् स्निग्धमोदनम्। मत्स्यानां शूकराणां वा। मत्स्यानां शूकराणां वा। रसैर्दध्युत्तरेण वा। रसैर्दध्युत्तरेण वा। ततः श्लेष्मणि संवृद्धे। ततः श्लेष्मणि संवृत्ते। वमनं पाययेत्तु तम्। वमनं पाययेत्तु तम्। पिप्पली सैन्धवक्षौद्रैः। पिप्पली सैन्धवक्षौद्रैः। युक्तं वाताविरोधि यत्। युक्तं वाताविरोधि यत्। निर्हृते सुखमाप्नोति। निर्हृते सुखमाप्नोति। स कफे दुष्टविग्रहे। स कफे दुष्टविग्रहे। स्रोतस्सु च विशुद्धेषु। स्रोतस्सु च विशुद्धेषु। चरत्यविहतोऽनिलः। चरत्यविहतोऽनिलः। लीनश्च दोषशेषः स्यात्। लीनश्च दोषशेषः स्यात्। धूमैस्तं निर्हरेद्बुधः। धूमैस्तं निर्हरेद्बुधः। हरिद्रां पत्रमेरण्डम्। हरिद्रां पत्रमेरण्डम्। मूलं लाक्षां मनःशिलाम्। मूलं लाक्षां मनःशिलाम्। सदेव दार्वलं मांसि। सदेव दार्वलं मांसि। पिष्ट्वा वर्तिं प्रकल्पयेत्। पिष्ट्वा वर्तिं प्रकल्पयेत्। तां घृताक्तां पिबेद्धूमम्। तां घृताक्तां पिबेद्धूमम्। यवैर्वा घृतसंयुतैः। यवैर्वा घृतसंयुतैः। मधुच्छिष्टं सर्जरसम्। मधुच्छिष्टं सर्जरसम्। घृतं मल्लकसम्पुटे। घृतं मल्लकसम्पुटे। कृत्वा धूमं पिबेत् शृङ्गम्। कृत्वा धूमं पिबेत् शृङ्गम्। बालं वा स्नायुवा गवाम्। बालं वा स्नायुवा गवाम्। स्योनाकवर्धमानानाम्। स्योनाकवर्धमानानाम्। नाडीं शुष्कां कुशस्य वा। नाडीं शुष्कां कुशस्य वा। पद्मकं गुग्गुलुं लोहम्। पद्मकं गुग्गुलुं लोहम्। शल्लकीं वा घृताप्लुतम्। शल्लकीं वा घृताप्लुतम्। स्वरक्षीणातिसारासृक्। स्वरक्षीणाति सारास्रे पित्तदाहानुबन्धजान् पित्तदाहानुबन्धजान् मधुरस्निग्धशीताद्यैः मधुरस्निग्धशीताद्यैः हिक्काश्वासानुपाचरेत् हिक्काश्वासानुपाचरेत्। न स्वेद्या पित्तदाहार्ता न स्वेद्या पित्तदाहार्ता रक्तस्वेदातिवर्तिनः रक्तस्वेदातिवर्तिनः क्षीणधातुबलारुक्षा क्षीणधातुबलारुक्षा गर्भिण्यश्चापि पित्तलाः गर्भिण्यश्चापि पित्तलाः कोष्णैकाममुरः कण्ठम् कोष्णैकाममुरः स्नेहसेकैः सशर्करैः स्नेहसेकैः सशर्करैः उत्कारिकोपनाहैश्च उत्कारिकोपनाहैश्च स्वेदयेन् मृदुभीक्षणम् स्वेदयेन् मृदुभीक्षणम् तिलोमामाशगोधूमा तिलोमामाशगोधूमा चूर्णैर्वातहरैः सह चूर्णैर्वातहरैः सह स्नेहैश्चोत्कारिकासाम्लैः स्नेहैश्चोत्कारिकासाम्लैः सक्षीरैर्वा कृता हिता सक्षीरैर्वा कृता हिता नवज्वरामदोषेषु नवज्वरामदोषेषु रुक्षस्वेदं विलङ्घनम् रुक्षस्वेदं विलङ्घनम् समीक्ष्योल्लेखनं वापि समीक्ष्योल्लेखनं वापि कारयेद्लवणाम्बुना कारयेद्लवणाम्बुना अतियोगोत्थितं वातम् अतियोगोत्थितं वातम् दृष्ट्वा वातहरैर्भिषक् दृष्ट्वा वातहरैर्भिषक् रसाद्यैर्नातिशीतोष्णैः रसाद्यैर्नातिशीतोष्णैः अभ्यङ्गैश्च शमं नयेत् अभ्यङ्गैश्च शमं नयेत् उदावर्ते तथात्माने उदावर्ते तथात्माने मातुलुङ्गाम्लवेतसैः मातुलुङ्गाम्लवेतसैः हिङ्गूपीलुबिडैश्चानम् हिङ्गूपीलुबिडैश्चान्नम् युक्तं स्यादनुलोमनम् युक्तं स्यादनुलोमनम् हिक्काश्वासामयि ह्येको हिक्काश्वासामयि ह्येको बलवान् दुर्बलो परः बलवान् दुर्बलो परः कफादिकस्तथैवैको कफादिकस्तथैवैको रुक्षो बह्वनिलो परः रुक्षो बह्वनिलो परः कफाधिके बलस्थे च कफाधिके बलस्थे च वमनं सविरेचनम् वमनं सविरेचनम् कुर्यात् पथ्याशिने धूम। कुर्याथत्याशिने धूमा। लेहादिशमनं ततः। लेहादिशमनं ततः। वातिकान् दुर्बलान् बालान्। वातिकान् दुर्बलान् बालान्। वृद्धांश्चानिलसूदनैः। वृद्धांश्चानिलसूदनैः। तर्पयेदेव शमनैः। तर्पयेदेव शमनैः। स्नेहयूषरसाधिभिः। स्नेहयूषरसादिभिः। अनुत्क्लिष्टकफास्विन्न। अनुत्क्लिष्टकफास्विन्न। दुर्बलानां विशोधनात्। दुर्बलानां विशोधनात्। वायुर्लब्धास्पदो मर्म। वायुर्लब्धास्पदो मर्म। संशोष्याशु हरेदसून्। संशोष्याशु हरेदसून्। दृढान् बहुकफांस्तस्मात्। धृतान् बहुकफांस्तस्मात्। रसैरानूपवारिजैः। रसैरानूपवारिजैः। तृप्तान् विशोधयेत् स्विन्नान्। तृप्तान् विशोधयेत् स्विन्नान्। ब्रह्मयेद् इतरान् भिषक्। ब्रह्मयेद् इतरान् भिषक्। बर्हितित्तिरिदक्षाश्च। बर्हितित्तिरिदक्षाश्च। जाङ्गलाश्च मृगद्विजाः। जाङ्गलाश्च मृगद्विजाः। दशमूलीरसे सिद्धाः। दशमूलीरसे सिद्धाः। कौलत्थे वारसे हिताः। कौलत्थे वारसे हिताः। निदिग्धिकां बिल्वमध्यम्। निदिग्धिकां बिल्वमध्यम्। कर्कटाख्यां दुरालभाम्। कर्कटाख्यां दुरालभाम्। त्रिकण्टकं गुडूचीं च। त्रिकण्टकं गुडूचीं च। कुलत्थांश्च सचित्रकान्। कुलत्थांश्च सचित्रकान्। जले पक्त्वा रसपूत। जले पक्त्वा रसपूत। पिप्पलीघृतभर्जितः। पिप्पलीघृतभर्जितः। सनागरः सलवणः। सनागरः सलवणः। स्याद्यूषो भोजने हितः। स्याद्यूषो भोजने हितः। रास्नां बलां पञ्चमूलम्। रास्नां बलां पञ्चमूलम्। हृस्वं मुद्गान् सचित्रकान्। हृस्वं मुद्गान् सचित्रकान्। पक्त्वाम्भसि रसे तस्मिन्। पक्त्वाम्भसि रसे तस्मिन्। यूषः साध्यश्च पूर्ववत्। यूषः साध्यश्च पूर्ववत्। पल्लवान् मातुलुङ्गस्य। पल्लवान् मातुलुङ्गस्य। निम्बस्य कुलकस्य च। निम्बस्य कुलकस्य च। पक्त्वा मुद्गांश्च सव्योषान्। पक्त्वा मुद्गांश्च सव्योषान्। क्षारयूषं विपाचयेत्। क्षारयूषं विपाचयेत्। दत्त्वा सलवणं क्षारम्। दत्त्वा सलवणं क्षारम्। शिग्रूणि मरिचानि च। शिग्रूणि मरिचानि च। युक्त्या संसाधितो यूषो। युक्त्या संसाधितो यूषो। हिक्काश्वासविकारनुत्। हिक्काश्वासविकारनुत्। कासमर्दकपत्राणाम्। कासमर्दकपत्राणाम्। यूषशोभाञ्जनस्य च। यूषशोभाञ्जनस्य च। शुष्कमूलकयूषश्च। शुष्कमूलकयूषश्च। हिक्काश्वासनिवारणः। हिक्काश्वासनिवारणः। सदधिव्योषसर्पिष्को। सदधिव्योषसर्पिष्को। यूषो वातार्कजोहितः। यूषो वातार्कजोहितः। शालिषष्टिकगोधूमा। शालिषष्टिकगोधूमा। यवान्नान्यनवानि च। यवान्नान्यनवानि च। हिङ्गुसौवर्चला जाजी। हिङ्गुसौवर्चला जाजी। बिडपौष्करचित्रकैः। बिडपौष्करचित्रकैः। सिद्धा कर्कटशृङ्ग्या च। सिद्धा कर्कटशृङ्गा च। यवाघुश्वासहिक्किनाम्। यवाघुश्वासहिक्किनाम्। दशमूलीषटीरास्ना। दशमूलीषटीरास्ना। पिप्पलीमूलपौष्करैः। पिप्पलीमूलपौष्करैः। शृङ्गी तामलकी भार्गी। शृङ्गी तामलकी भार्गी। गुडूची नागराम्बुभिः। गुडूची नागराम्बुभिः। यवागूं विधिना सिद्धाम्। यवागूं विधिना सिद्धाम्। कषायं वा पिबेन्नरः। कषायं वा पिबेन्नरः। कासहृद्ग्रहपार्श्वार्ती। कासहृद्ग्रहपार्श्वार्ती। हिक्काश्वासप्रशान्तये। हिक्काश्वासप्रशान्तये। पुष्कराः पशटिव्योष। पुष्कराः पशटिव्योष। मातुलुङ्गां लवेतसैः। मातुलुङ्गां लवेतसैः। योजयेदन्नपानानि। योजयेदन्नपानानि। ससर्पिर्बिडहिङ्गुभिः। ससर्पिर्बिडहिङ्गुभिः। दशमूलस्य वाक्वाथम्। दशमूलस्य वाक्वाथम्। अथवा देवदारुणः। अथवा देवदारुणः। तृषितो मदिरां वापि। तृषितो मदिरां वापि। हिक्काश्वासी पिबेन्नरः। हिक्काश्वासी पिबेन्नरः। पाठां मधुरसां रास्नां। पाठां मधुरसां रास्नां। सरलं देवदारु च। सरलं देवदारु च। प्रक्षाल्य जर्जरीकृत्य। प्रक्षाल्य जर्जरीकृत्य सुरामण्डे निधापयेत्। सुरामण्डे निधापयेत्। तं मन्दलवणं कृत्वा। तं मन्दलवणं कृत्वा। भिषक् प्रसृतसंमितम्। भिषक् प्रसृतसंमितम्। पाययेत्तु ततो हिक्का। पाययेत्तु ततो हिक्का। श्वासश्चैवोपशाम्यति। श्वासश्चैवोपशाम्यति। हिङ्गु सौवर्चलं कोलम्। हिङ्गु सौवर्चलं कोलम्। समङ्गां पिप्पलीं बलाम्। समङ्गां पिप्पलीं बलाम्। मातुलुङ्गरसे पिष्टम्। मातुलुङ्गरसे पिष्टम्। आरनालेन वा पिबेत्। आरनालेन वा पिबेत्। सौवर्चलं नागरं च। सौवर्चलं नागरं च। भार्गीं द्विशर्करायुतम्। भार्गीं द्विशर्करायुतम्। उष्णाम्बुना पिबेतेतत्। उष्णाम्बुना पिबेदेतत्। हिक्काश्वासविकारनुत्। हिक्काश्वासविकारनुत्। भार्गीनागरयोः कल्कम्। भार्गीनागरयोः कल्कम्। मरीचक्षारयोस्तथा। मरीचक्षारयोस्तथा। पीतद्रुचित्रकास्फोता। पीतद्रुचित्रकास्फोता। मूर्वाणां चाम्बुना पिबेत्। मूर्वाणां चाम्बुना पिबेत्। मधुलिका तु गाक्षीरी। मधुलिका तु गाक्षीरी। नागरं पिप्पली तथा। नागरं पिप्पली तथा। उत्कारिका घृते सिद्धा। उत्कारिका घृते सिद्धा। श्वासे पित्तानुबन्धजे। श्वासे पित्तानुबन्धजे। श्वाविधं शशमांसं च। श्वाविधं शशमांसं च। शल्लकस्य च शोणितम्। शल्लकस्य च शोणितम्। पिप्पलीघृतसिद्धानि। पिप्पलीघृतसिद्धानि। श्वासे वातानुबन्धजे। श्वासे वातानुबन्धजे। सुवर्चलारसो दुग्धम्। सुवर्चलारसो दुग्धम्। घृतं त्रिकटुकान्वितम्। घृतं त्रिकटुकान्वितम्। शाल्योदनस्यानुपानम्। शाल्योदनस्यानुपानम्। वातपित्तानुगेहितम्। वातपित्तानुगेहितम्। शिरीषपुष्पस्वरस। शिरीषपुष्पस्वरस। सप्तपर्णस्य वा पुनः। सप्तपर्णस्य वा पुनः। पिप्पली मधुसंयुक्ता। पिप्पली मधुसंयुक्ता। कफपित्तानुगे मतः। कफपित्तानुगे मतः। मधुकं पिप्पलीमूलम्। मधुकं पिप्पलीमूलम्। गुडो गोष्वशकृद्रसः। गुडो गोष्वशकृद्रसः। घृतं क्षौद्रं कासश्वास। घृतं क्षौद्रं कासश्वासा। हिक्काभिष्यन्दिनां शुभम्। हिक्काभिष्यन्दिनां शुभम्। खराश्वोष्ट्रवराहाणाम्। खराश्वोष्ट्रवराहाणाम्। मेषस्य च गजस्य च। मेषस्य च गजस्य च। चकृद्रसं बहुकफे। चकृद्रसं बहुकफे। चैकैकं मधुना पिबेत्। चैकैकं मधुना पिबेत्। क्षारं चाप्यश्वगन्धाया। क्षारं चाप्यश्वगन्धाया। लिह्यान्नाक्षौद्रसर्पिषा। लिह्यान्नाक्षौद्रसर्पिषा। मयूरपादनालं वा। मयूरपादनालं वा। शकलं शल्लकस्य वा। शकलं शल्लकस्य वा। श्वाविज्जाण्डकचाषाणाम्। श्वाविज्जाण्डकचाषाणाम्। रोमाणि कुररस्य वा। रोमाणि कुररस्य वा। शृङ्ग्येकद्विषफानां वा। शृङ्ग्येकद्विषफानां वा। चर्मास्थीनि खुरांस्तथा। चर्मास्थीनि खुरांस्तथा। सर्वाण्यैकैकशो वापि। सर्वाण्यैकैकशो वापि। दग्ध्वा क्षौद्रघृतान्वितम्। दग्ध्वा क्षौद्रघृतान्वितम्। चूर्णं लिढ्वाजयेत् कासम्। चूर्णं लिढ्वाजयेत् कासम्। हिक्कां श्वासं च दारुणम्। हिक्कां श्वासं च दारुणम्। एते हि कफसंवृद्ध। एते हि कफसंवृद्धा। गतिप्राणप्रकोपजाः। गतिप्राणप्रकोपजा। तस्मात् तन्मार्गशुद्ध्यर्थम्। तस्मात् तन्मार्गशुद्ध्यर्थम्। देयालेहाननिष्कफे। देयालेहाननिष्कफे। काशिनेच्छर्दनं दद्यात्। काशिनेच्छर्दनं दद्यात्। करभङ्गे च बुद्धिमान्। करभङ्गे च बुद्धिमान्। वातश्लेष्महरैर्युक्तम्। वातश्लेष्महरैर्युक्तम्। तमकेतुविरेचनम्। तमकेतुविरेचनम्। उदीर्यते भृशतरम्। उदीर्यते भृशतरम्। मार्गरोधाद्वहज्जलम्। मादयोद्वार्तहर्षलम्। यथा तथानिलस्तस्य। यथा तथानिलस्तस्य। मार्गं नित्यं विशोधयेत्। मार्गं नित्यं विशोधयेत्। शटीचोरकजीवन्ति। शटीचोरकजीवन्ति। वग्मुस्तं पुष्कराह्वयम्। वग्मुस्तं पुष्कराह्वयम्। सुरसं तामलक्येला। सुरसं तामलक्येला। पिप्पल्यगुरुनागरम्। पिप्पल्यगुरुनागरम्। वालकं च समं चूर्णम्। वालकं च समं चूर्णम्। कृत्वाष्टगुणशर्करम्। कृत्वाष्टगुणशर्करम्। सर्वथा तमके श्वासे। सर्वथा तमके श्वासे। हिक्कायां च प्रयोजयेत्। हिक्कायां च प्रयोजयेत्। मुक्ता प्रवालवैडूर्य। मुक्ता प्रवालवैडूर्या। शङ्खस्फटिकमञ्जनम्। शङ्खस्फटिकमञ्जनम्। ससारगन्धकाचार्क। ससारगन्धकाचार्का। सूक्ष्मैलालवणद्वयम्। सूक्ष्मैलालवणद्वयम्। ताम्रायोरजसी रूप्यम्। ताम्रायो रजसी रूप्यम्। ससौगन्धिकसीसकम्। ससौगन्धिकसीसकम्। जातिफलं शणाद्बीजम्। जातिफलं जनाबीजम्। अपामार्गस्य तण्डुलाः। अपामार्गस्य तण्डुलाः। एषां पाणितलं चूर्णम्। एषां पाणितलं चूर्णम्। तुल्यानां क्षौद्रसर्पिषा। तुल्यानां क्षौद्रसर्पिषा। हिक्कां श्वासं च कासं च। हिक्कां श्वासां च कासं च। लीढमाशु नियच्छति। लीढमाशु नियच्छति। अञ्जनातिमिरं काचम्। अञ्जनातिमिरं काचम्। नीलिकां पुष्पकं तमः। नीलिकां पुष्पकं तमः। मल्यं कण्डूमभिष्यन्दम्। मल्यं कण्डूमभिष्यन्दम्। मर्म चैव प्रणाशयेत्। मर्म चैव प्रणाशयेत्। इति मुक्ताद्यं चूर्णम्। इति मुक्ताद्यं चूर्णम्। षटीपुष्करमूलानाम्। षटीपुष्करमूलानाम्। चूर्णमामलकस्य च। चूर्णमामलकस्य च। मधुनां संयुतं लेह्यम्। मधुना संयुतं लेह्यम्। चूर्णं वा काललोहजम्। चूर्णं वा काललोहजम्। सशर्करां तामलकीम्। सशर्करां तामलकीम्। द्राक्षां गोष्वशकृद्रसम्। द्राक्षां गोष्वशकृद्रसम्। तुल्यं गुडं नागरं च। तुल्यं गुडं नागरं च। प्राशयेन्नावयेत् तथा। प्रशायेत् नावयेत् तथा। प्राशयेन्नावयेत् तथा। प्राशयेन्नावयेत् तथा। लशुनस्य पलाण्डोर्वा। लशुनस्य पलाण्डोर्वा। मूलं गृञ्जनकस्य वा। मूलं गृञ्जनकस्य वा। नावयेच्चन्दनं वापि। नावयेच्चन्दनं वापि। नारीक्षीरेण संयुतम्। नारीक्षीरेण संयुतम्। सुखोष्णं घृतमण्डं वा। सुपोष्णं घृतमन्दं वा। सैन्धवेनावचूर्णितम्। सैन्धवेनावचूर्णितम्। नावयेन्माक्षिकीं विष्ठाम्। नावयेन्माक्षिकीं विष्ठाम्। अलक्तकरसेन वा। अलक्तकरसेन वा। नारीक्षीरेण सिद्धं वा। नारीक्षीरेण सिद्धं वा। सर्पिर्मधुरकैरपि। सर्पिर्मधुरकैरपि। पीतं नस्तो निषिक्तं वा। पीतं नस्तो निषिक्तं वा। सद्यो हि कां नियच्छति। सद्यो हि कां नियच्छति। सकृदुष्णं सकृच्छीतम्। सकृदुष्णं सकृच्छीतम्। व्यत्यासाद् हिक्किनां पयः। व्यत्यासाद् हिक्किनां पयः। पानेन स्थक्रियायां वा। पानेन स्थक्रियायां वा। शर्करा मधुसंयुतम्। शर्करा मधुसंयुतम्। अधोभागैर्घृतं सिद्धम्। अधोभागैर्घृतं सिद्धम्। सद्यो हि कां नियच्छति। सद्यो हि कां नियच्छति। पिप्पली मधुयुक्तौ वा। पिप्पली मधुयुक्तौ वा। रसौ धात्री कपित्थयोः। रसौ धात्री कपित्थयोः। लाजालाक्षा मधुद्राक्षा। लाजालाक्षा मधुद्राक्षा। पिप्पल्यश्वशकृद्रसान्। पिप्पल्यश्वशकृद्रसान्। लिह्यात् कोलमधुद्राक्षा। लिह्यात् कोलमधुद्राक्षा। पिप्पलीनागराणि वा। पिप्पलीनागराणि वा। शीताम्बुसेखः सहसा। शीताम्बुसेखः सहसा। त्रासो विस्मापनं भयम्। त्रासो विस्मापनं भयम्। क्रोधहर्षप्रियोद्वेगा। क्रोधहर्षप्रियोद्वेगा। हिक्का प्राच्यावनामताः। हिक्का प्राच्यावनामताः। हिक्का श्वासविकाराणाम्। हिक्का श्वासविकाराणाम्। निदानं यत्प्रकीर्तितम्। निदानं यत्प्रकीर्तितम्। वर्ज्यमारोग्यकामैस्तत्। वर्ज्यमारोग्यकामैस्तत्। हिक्का श्वासविकारिभिः। हिक्का श्वासविकारिभिः। हिक्का श्वासानुबन्धाये। हिक्का श्वासानुबन्धाये। शुष्कोरः कण्ठतालुकाः। शुष्कोरः कण्ठतालुकः। प्रकृत्या रूक्षदेहाश्च। प्रकृत्या रूक्षदेहाश्च। सर्पिर्भिस्तानुपाचरेत्। सर्पिर्भिस्तानुपाचरेत्। दशमूलरसे सर्पी। दशमूलरसे सर्पी। दधिमण्डे च साधयेत्। दधिमण्डे च साधयेत्। कृष्णासौवर्चलक्षार। कृष्णासौवर्चलक्षारा। वैहस्तः हिङ्गुचोरकैः। वरस्य हिङ्गुचोरकैः। वयस्था हिङ्गुचोरकैः। वयस्था हिङ्गुचोरकैः। कायस्थया च तत्पानात्। कायस्थया च तत्पानात्। हिक्काश्वासौ प्रणाशयेत्। हिक्काश्वासौ प्रणाशयेत्। तेजोवत्यभयां कुष्ठम्। तेजोवत्यभयकुष्ठम्। पिप्पलीकटुरोहिणी। पिप्पलीकटुरोहिणी। भूतिकं पौष्करं मूलम्। भूतिकं पौष्करं मूलम्। पलाशश्चित्रकः षटी। पलाशश्चित्रकः षटी। सौवर्चलं तामलकी। सौवर्चलं तामलकी। सैन्धवं बिल्वपेशिका। सैन्धवं बिल्वपेशिका। ताली सपत्रं जीवन्ति। ताली सपत्रं जीवन्ति। वचातैरक्षसंमितैः। वचातैरक्षसंमितैः। हिङ्गुपादैर्घृतप्रस्थम्। हिङ्गुपादैर्घृतप्रस्थम्। प्रचेतो ये चतुर्गुणे। प्रचेतो ये चतुर्गुणे। एतद्यथा बलं पीत्वा। एतद्यथा बलं पीत्वा। हिक्काश्वासौ जयेन्नरः। हिक्काश्वासौ जयेन्नरः। शोथानिलार्षो गृहणी। शोथानिलार्षो गृहणी। हृत्पार्श्वरुज एव च। हृत्पार्श्वरुज एव च। इति तेजोवत्यादिघृतम्। इति तेजोवत्यादिघृतम्। मनःशिला सर्जरस। मनःशिला सर्जरस। लाक्षारजनिपद्मकैः। सलाक्षारजनिपद्मकैः। मञ्जिष्ठैलैश्च कर्षांशैः। मञ्जिष्ठैलैश्च कर्षांशैः। प्रस्थसिद्धो घृताद्हितः। प्रस्थसिद्धो घृताद्हितः। जीवनीयोपसिद्धं वा। जीवनीयोपसिद्धं वा। सक्षौद्रं लेहयेत् घृतम्। सक्षौद्रं लेहयेत् घृतम्। त्र्यूषणं दाधिकं वापि। त्र्यूषणं दाधिकं वापि। पिबेत् वा सा घृतं तथा। पिबेत् वा सा घृतं तथा। इति मनःशिलादिघृतम्। इति मनःशिलादिघृतम्। यत्किञ्चित् कफवातघ्नम्। यत्किञ्चित् कफवातघ्नम्। उष्णं वातानुलोमनम्। उष्णं वातानुलोमनम्। भेषजं पानमत्रं वा। भेषजं पानमन्नं वा। भेषजं पानमत्रं वा। भेषजं पानमत्रं वा। तद्हितं श्वासहिक्किने। तद्हितं श्वासहिक्किने। वातकृद्वा कफहरम्। वातकृत्वा कफहरम्। कफकृत्वा निलापहम्। कफकृत्वा निलापहम्। कार्यं नैकान्तिकं ताभ्याम्। कार्यं नैकान्तिकं ताभ्याम्। प्राह्यश्रेयो निलापहम्। प्रायश्रेयो निलापहम्। सर्वेषां बृंहणे ह्यल्प। सर्वेषां बृंहणे ह्यल्प। शक्यश्च प्रायशो भवेत्। शक्यश्च प्रायशो भवेत्। नात्यर्थं शमने पायो। नात्यर्थं शमने पायो। भृशो शक्यश्च कर्षणे। भृशो शक्यश्च कर्षणे। दुर्जयत्वे समुत्पत्तौ। Yurjayet. One shloka is left, 150. Okay. तस्मात् शुद्धानशुद्धांश्च। तस्मात् शुद्धानशुद्धांश्च। शमनैर्बृंहणैरपि। शमनैर्बृंहणैरपि। हिक्काश्वासार्दितान् जन्तून्। हिक्काश्वासार्दितान् जन्तून्। प्रायशः समुपाचरेत्। प्रायशः समुपाचरेत्। दुर्जयत्वे समुत्पत्तौ। दुर्जयत्व समुत्पत्तौ। क्रियैकत्वे च कारणम्। क्रियैकत्वे च कारणम्। लिङ्गं पथ्यं च हिक्कानाम्। लिङ्गं पथ्यं च हिक्कानाम्। श्वासानां चिह दर्शितम्। श्वासानां चिह दर्शितम्। इत्यग्निवेशकृते तन्त्रे। इत्यग्निवेशकृते तन्त्रे। चरकप्रतिसंस्कृते। चरकप्रतिसंस्कृते। अप्राप्ते दृढबलसम्पूरिते। अप्राप्ते दृढबलसम्पूरिते। चिकित्सास्थाने। चिकित्सास्थाने। हिक्काश्वासचिकित्सितं नाम। हिक्काश्वासचिकित्सितं नाम। सप्तदशोऽध्यायः। सप्तदशोऽध्यायः। Thank you. Thank you so much. Okay, we finished 17th chapter, and yes. All the shlokas in this 17th chapter are in Anushtup Chanda. This is one type of chanda. Anushtup Chanda. Some other chandas are also there. According to context, I will explain that. Thank you. Next Thank you session, so much. We will chant 18th chapter. Yeah, next class we will chant 18. Thank you so much. Thank you all for joining us. Thank you. Yes. Okay. Bye-bye. Bye.